आदौ निर्विघ्नपरसमाभ्यर्थं श्रीमहागणाधिपतिपूजाः करिष्ये ओङ्कारस्मुखे विष्णुकण्ठपरसमाकृताः मूले तत्रस्थि चौब्रह्ममध्ये मातृणाकृताः कुक्षौदसाग्रा सर्वे सप्त श्रीभावसुन्दरा अद्वेदोजे दिर्वेदो सामवेदकर्मणः अन्यैच्छस्वैता सर्वे तौ भ्रान्तिमाकृताः पापो वैं सर्वं विश्वभूतान्यपप्राणा वा ओम् आपोष्टामयोपवहातान बुद्धेदान अहेरणा चक्षसेयोगशवतमोहतः दशभामि देहनः उषधीरव मातरः तस्माहण्डमोहशक्याय जन्मदा आपोजनीयतायनः ओम् आपोष्टामयोपवहातान बुद्धेदान अहेरणा चक्षसेयोगशवतमोहतः तस्याभाजीय देहनः उषधीरव मातरः ಸ್ನಾನಿ
ध्रुवं देना जागरण ध्रुवं देवो बृहस्पति ध्रुवं दैंद्र शाग्निश्च राशं धारयतां मोक्षकाले सूर्यादीनां नवानां ग्रहणं अत्यंत आनुभूयता प्रलसति ఈశాన సర్వ విద్యానాం ఈశ్వర సర్వభూతానాం బ్రహ్మాదివ దృష్టం మనోదివ దృష్టం శివోమే
तन्नो दुर्गे प्रचोदयात् महादेव्य जय विघ्नः विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् आत्मपूर्वक प्रत्यक्ष नमस्कारान् समर्पयामि। Thank you.
సార్ కొంచెం ఆడాడు చూస్తుంది చదువు Thank you.